अथ 38 सर्गः। वायसवृत्तान्तकथनम्। ततः स कपिशार्दूल तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। ततः स कपिशार्दूल तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वान्न त्वं समर्थासि सागरं व्यतिवर्तितुं मामदिष्टाय विस्तीर्णं शतयोजनमायतम्। द्वितीयं कारणं यच्छ ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी। एतत्ते देवि सदृशं पत्न्या तस्य महात्मनः काच्यन्या त्वामृते देवी ब्रूयाद्वचनमीदृशम्। श्रोष्यते चैव काकुत्सः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भाषितं च ममाग्रतः कारणैर्बहुभिर्देवीं रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत् समुदीरितम्। लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान् महोदधेः सामर्थ्यादात्मनश्चैव मयैतत् समुदीरितम्। इच्छामि त्वां समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतम्। यदि नोत्सहसे यातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छत्वं जानीयाद्राघवो हि यत्। एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रघृतिताक्षरम्। इदं श्रेष्ठमभिज्ञानं ब्रूयात्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्याज्ञदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्नां तवाङ्के समुपाविशम्। ततो मां स समायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामे स्म वायसम्। धारयन् स च मां काकां तत्रैव परिलीयते न चाप्युपारमन्मांसाद् भक्षार्थे बलिभोजनः। उत्कर्षन्त्यां च रशनां क्रुद्धायां मयि पक्षिणे स्रस्यमाने च वसने ततो दृष्ट्वा त्वयाख्यहम्। त्वयापहसिता चाहं क्रुद्धा संलज्जिता तथा भक्षगर्देन काकेन दारिता त्वामुपागता। आसीनस्य च तेष्ट्रान्तां पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता। बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जती लक्षिताहं त्वया नाथ वायसेन प्रकोपिता। परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः।
स तत्र पुनरेवाथां वायसः समुपागमत्। ततः सुप्तप्रबुद्धां मां राघवाङ्कात् समुत्थिताम्। वायसः सहसागम्य विररादास्तनान्तरे पुनः पुनरथोत्पत्य विददार समां वृषम्। ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत्कृष्यमानयोम्। स मया बोधितः श्रीमान् सुखसुप्तः परन्तपः स मां दृष्ट्वा महाबाहो वितुन्नं तनयोस्तदा। आशीविषैव क्रुद्धः श्वसन् वाक्यमभाषतां केन ते नागनासोरो विक्षतं वै स्तनान्तरम्। कः क्रीडति सरोषेण पञ्चवक्रेण भोगिनां वीक्षमाणस्ततस्तं वै वायसं समुदैक्षताम्। नखैः सुरधिरैस्तीक्ष्णैः मामेवाभिमुखं स्थितं पुत्रः किल सशक्रस्य वायसः पततां वरः। दरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः। वायसे कृतवान् क्रूरां मतिं मतिमितां वरः स दर्भं संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत्। स दीप्त इव कालाग्निं जज्वालाभिमुखो द्विजं स तं प्रदीप्तं चिक्षेपां दर्भं तं वायसं प्रति। ततस्तं वायसं दर्भः सोम्बरेऽनुजगामतम् अनुसृप्तस्तदा काको जगामा विविधां गतिम्। त्राणकामा इमं लोकं सर्वं वै विचचारः स पित्रा च परित्यक्तः सुरैः सर्वैर्महर्षिभिः। त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः स तं निपतितं भूमौ शरण्यः शरणागतम्। पदार्कमपि काकुत्सः कृपया पर्यपालयत् परिद्योनं विषण्णं च स तमायान्तमब्रवीत्। मोघं कर्तुं न शक्यन्तो ब्राह्ममस्त्रं तदुच्यताम्। हिनस्तु दक्षिणाक्षे त्वच्चर इत्यथ सोऽब्रवीत्। ततस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं दत्त्वा सदक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः। स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम्। मत्कृते काकमात्रे तो ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरे त्वत्तः क्षमसे तं महीपते। स कुरुष्व महोत्साहं कृपां मयि नरर्षभा त्वया नाथवती नाथा ह्यनाथा इव दृश्यते। आनृशंस्यं परो धर्म त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम्। अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं भर्तारं स समुद्रायां धरण्या वासवोपमम्। एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षसो न योजयसि राघवा। न नागा नापि गन्धर्वा
नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ताः प्रतिसमीहितुम् तस्य वीर्यवतः कश्चित् यद्यस्ति मयि संभ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वाव्यग्निसमतेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन् महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परन्तपो वैदेह्यावचनं श्रुत्वा करुणं साष्टुभाषितम् अथाब्रवीन् महातेजा हनुमान् मारुतात्मजः तच्छोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रो महाबलो त्वद्दर्शनकृतोत्साहो लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हर्योऽपि समागताः इत्युक्तवती तस्मिन् च सीता सुरसुतोपमाम् उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम् कौसल्यालोकभर्तारं सुषुवे यं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादयाम् स्रजच्च सर्वरत्नानि प्रिया याश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभम् पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्राजितो रामं सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन्वने सिंहस्कन्धो महाबाहो मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् ह्रियमाणां तदा वीरो न तु मां वेदलक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिताम् राजपुत्रः प्रियः श्रेष्ठः सदृशः स्वशुरस्य मे मत्तप्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो दुर्यस्यान्तो तामुद्वहति वीर्यवान् यन्द्रष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् स ममार्थाय कुशलं वक्तव्यो वचनान् मम मृदु नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवत्सत्समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाच्च मे नाथं शूरं रामं पुनः पुनः
जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धा मां निकृत्य पापकर्मणां त्रातुमर्हसि वीरत्वं पातालाद्दिवकौशिकीम् ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवे येते सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनोत्तमम् अङ्गुल्या योजयामास नक्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतः स्थितः हर्षेण महता युक्तः सीतादर्शनजेन च हृदयेन गतो रामं शरीरेण तु निष्ठितः मणिवरमुपगह्य तं महार्घं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे मणिवरमुपगह्य तं महार्घं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे इति श्रीमद्रामायणे सुन्दरकाण्डे 38 सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नसमेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम।